ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य 12 पाठः। 12 अकारान्तः पुल्लिङ्गः 12 शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। 12 विशेषणं पाठः विशेष्यः। 2 च 10 च 12 द्वादशानां पूरणः 12। 12वां पाठ। अमर्षिणां कपीनाम्। अमर्षिणां नकारान्तः पुल्लिङ्गः अमर्षिन् शब्दः षष्ठी विभक्तिः बहुवचनं। कपीनाम् इकारान्तः पुल्लिङ्गः कपि शब्दः षष्ठी विभक्तिः बहुवचनम्। अमर्षिणां विशेषणं कपीनां विशेष्यः। मर्षः स्यास्तीति मर्षी न मर्षी अमर्षी तेषाम् अमर्षिणाम्। असहनशील बंदरों की कथा। आसीत् कस्मिंश्चित् वनभागे किमपि वानरयूथम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कस्मिंश्चित् अव्ययः वनभागे अकारान्तः पुल्लिङ्गः वनभागशब्दः सप्तमी विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः वानरयूथम् अकारान्तः नपुंसकलिङ्ग वानरयूथ शब्दः प्रथमा विभक्तिः एकवचनं। कस्मिंश्चित् विशेषणं वनभागे विशेष्यः। किं विशेषणं वानरयूथं विशेष्यः। वनस्य भागः वनभागः तस्मिन् वनभागे। वानराणां यूथं वानरयूथं। किसी वन प्रदेश में कोई बंदरों का झुंड था। तस्य कोपि बलिष्ठः कपिर् नायको भवत्। तस्य सर्वनाम नपुंसकलिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः। बलिष्ठः अकारान्तः पुल्लिङ्गः बलिष्ठ शब्दः प्रथमा विभक्तिः एकवचनं। कपिः इकारान्तः पुल्लिङ्गः कपि शब्दः प्रथमा विभक्तिः एकवचनं। नायकः अकारान्तः पुल्लिङ्गः नायक शब्दः प्रथमा विभक्तिः एकवचनम् अभवत्। भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कः बलिष्ठः नायकः विशेषणानि कपिः विशेष्यः। अतिशयेन बलवान बलिष्ठः। उसका कोई बलवान बंदर राजा हुआ। ते कपयो न कुत्रापि गृहमरचयन्। ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। कपयः इकारान्तः पुल्लिङ्गः कपि शब्दः प्रथमा विभक्तिः बहुवचनं। न अव्ययः कुत्र अव्ययः अपि अव्ययः। गृहम् अकारान्तः नपुंसकलिङ्ग गृह शब्दः द्वितीया विभक्तिः एकवचनम्। अरचयन् रच प्रत्ययत्ने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। ते विशेषणं कपयः विशेष्यः। वे बंदर कहीं भी घर को नहीं बनाए। किंतु भक्ष्यमन्विष्यतां तेषां यत्रैव संध्या समयो जायत तत्रैव कस्मिन्नपि तरौ नयन्ति स्म ते रात्रिम्। किंतु अव्ययः भक्ष्यम् अकारान्तः नपुंसकलिङ्ग भक्ष्य शब्दः द्वितीया विभक्तिः एकवचनम्। अन्विष्यतां तकारान्तः पुल्लिङ्गः अन्विष्यत् शब्दः षष्ठी विभक्तिः बहुवचनं। तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनं। यत्र अव्ययः एव अव्ययः। संध्यासमयः अकारान्तः पुल्लिङ्गः संध्यासमय शब्दः प्रथमा विभक्तिः एकवचनम्। अजायत जनि प्रादुर्भावे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तत्र अव्ययः एव अव्ययः। कस्मिन् सर्वनाम पुल्लिङ्ग किं शब्दः सप्तमी विभक्तिः एकवचनम् अपि अव्ययः। तरौ उकारान्तः पुल्लिङ्गः तरु शब्दः सप्तमी विभक्तिः एकवचनं। नयन्ति णीय प्रापणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं। स्म अव्ययः। ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। रात्रिम् इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः द्वितीया विभक्तिः एकवचनं। कस्मिन् विशेषणं तरौ विशेष्यः। संध्यायाः समयः संध्यासमयः। किंतु खाने के पदार्थ को ढूंढते हुए उनका जहाँ संध्या समय हुआ वहीं किसी पेड़ पर रात्रि को व्यतीत किए। अतः कदाचित् धेमंत समये सरित्तीरे कस्मिन्नपि वृक्षे तैः कपिभिः कृतो रात्रौ वासः। अथ अव्ययः
कदाचित् अव्ययः हेमन्तसमये अकारान्तः पुल्लिङ्गः हेमन्तसमये शब्दः सप्तमी विभक्तिः एकवचनं सरित्तीरे अकारान्तः नपुंसकलिङ्गः सरित्तीरे शब्दः सप्तमी विभक्तिः एकवचनं कस्मिन् सर्वनामपुल्लिङ्गः किं शब्दः सप्तमी विभक्तिः एकवचनम् अपि अव्ययः वृक्षे अकारान्तः पुल्लिङ्गः वृक्षशब्दः सप्तमी विभक्तिः एकवचनं तैः सर्वनामपुल्लिङ्गः तत् शब्दः तृतीया विभक्तिः बहुवचनं कपिभिः इकारान्तः पुल्लिङ्गः कपिशब्दः तृतीया विभक्तिः बहुवचनं कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनं रात्रौ इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः सप्तमी विभक्तिः एकवचनं वासः अकारान्तः पुल्लिङ्गः वासशब्दः प्रथमा विभक्तिः एकवचनं कस्मिन् विशेषणं वृक्षे विशेष्यः तैः विशेषणं कपिभिः विशेष्यः कृतः विशेषणं वासः विशेष्यः सरितः तीरं सरित्तीरं तस्मिन् सरित्तीरे हेमन्तस्य समयः हेमन्तसमयः तस्मिन् हेमन्तसमये किसी समय हेमंत ऋतु में नदी के तट पर किसी वृक्ष पर उन बंदरों के द्वारा रात्रि में वास किया गया। अभूतपूर्वेण हिमवातेन वेपमानान्यासंस्तेषां कलेवराणि अभूतपूर्वेण अकारान्तः पुल्लिङ्गः अभूतपूर्वशब्दः तृतीया विभक्तिः एकवचनं हिमवातेन अकारान्तः पुल्लिङ्गः हिमवातशब्दः तृतीया विभक्तिः एकवचनं वेपमानानि अकारान्तः नपुंसकलिङ्गः वेपमानशब्दः प्रथमा विभक्तिः बहुवचनं आसन् असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं तेषां सर्वनामपुल्लिङ्गः तत्शब्दः षष्ठी विभक्तिः बहुवचनं कलेवराणि अकारान्तः नपुंसकलिङ्गः कलेवरशब्दः प्रथमा विभक्तिः बहुवचनं अभूतपूर्वेण विशेषणं हिमवातेन विशेष्यः वेपमानानि विशेषणं कलेवराणि विशेष्यः पूर्वं भूतः भूतपूर्वः न भूतपूर्वः अभूतपूर्वः तेन अभूतपूर्वेण हिमः वातः हिमवातः तेन हिमवातेन अभूतपूर्व ठंडी हवा से उनके शरीर कांप रहे थे। महता क्लेशेन तेषां सा रात्रिर्व्यरमत् महता क्लेशेन तेषां सा रात्रिर्व्यरमत् महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनं क्लेशेन अकारान्तः पुल्लिङ्गः क्लेशशब्दः तृतीया विभक्तिः एकवचनं तेषां सर्वनामपुल्लिङ्गः तत्शब्दः षष्ठी विभक्तिः बहुवचनं सा सर्वनाम स्त्रीलिङ्गः तत्शब्दः प्रथमा विभक्तिः एकवचनं रात्रिः इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः प्रथमा विभक्तिः एकवचनं व्यरमत् विपूर्वक रमुक् क्रीडायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं महता विशेषणं क्लेशेन विशेष्यः सा विशेषणं रात्रिः विशेष्यः। बहुत कष्ट से उनकी वह रात्रि रुकी। प्रभात समये शीततर एव वायुरवहत् तेनासह्यो जातस्तरुनिवासः प्रभात समये अकारान्तः पुल्लिङ्गः प्रभात समय शब्दः सप्तमी विभक्तिः एकवचनं शीततरः अकारान्तः पुल्लिङ्गः शीततर शब्दः प्रथमा विभक्तिः एकवचनं एव अव्ययः वायुः उकारान्तः पुल्लिङ्गः वायुशब्दः प्रथमा विभक्तिः एकवचनं अवहत् वह प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं तेन सर्वनाम नपुंसकलिङ्गः तत्शब्दः तृतीया विभक्तिः एकवचनं असह्यः अकारान्तः पुल्लिङ्गः असह्य शब्दः प्रथमा विभक्तिः एकवचनं जातः अकारान्तः पुल्लिङ्गः जातशब्दः प्रथमा विभक्तिः एकवचनं तरुनिवासः अकारान्तः पुल्लिङ्गः तरुनिवासशब्दः प्रथमा विभक्तिः एकवचनं शीततरः विशेषणं वायुः विशेष्यः असह्यः जातः विशेषणे तरुनिवासः विशेष्यः प्रभातस्य समयः प्रभातसमयः तस्मिन् प्रभातसमये सोढुं योग्यः सह्यः न सह्यः असह्यः तरौ निवासः तरुनिवासः प्रातःकाल ठंडी ही हवा बही उससे पेड़ पर निवास करना असहनीय हुआ। अत्रांतरे भूम्यां दृष्टानि कांचित् रक्तानि गुंजाफलानि तैर्वानरैः अत्र अव्ययः अंतरे अव्ययः भूम्याम् इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनं दृष्टानि अकारान्तः
नपुंसकलिङ्गदृष्टशब्दः प्रथमा विभक्तिः बहुवचनं। कानिचित् अव्ययः रक्तानि अकारान्तः नपुंसकलिङ्ग रक्तशब्दः प्रथमा विभक्तिः बहुवचनं। गुञ्जाफलानि अकारान्तः नपुंसकलिङ्ग गुञ्जाफलशब्दः प्रथमा विभक्तिः बहुवचनं। तैः सर्वनामपुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः बहुवचनं। वानरैः अकारान्तः पुल्लिङ्गः वानरशब्दः तृतीया विभक्तिः बहुवचनं। दृष्टानि रक्तानि विशेषणे गुञ्जाफलानि विशेष्यः। तैः विशेषणं वानरैः विशेष्यः। इसी बीच उन बंदरों के द्वारा भूमि पर पड़े हुए कुछ लाल फल देखे गए, कुछ लाल गुंजाफल देखे गए। तानि वह्निकणा इति मत्वा तैः शीतं निवारयितुं तरुतलमवातरन् सहसेव ते प्लवङ्गमाः। तानि सर्वनाम नपुंसकलिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। वह्निकणाः अकारान्तः पुल्लिङ्गः वह्निकणशब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः मत्वा अव्ययः। तैः सर्वनाम नपुंसकलिङ्ग तत्शब्दः तृतीया विभक्तिः बहुवचनं। शीतम् अकारान्तः पुल्लिङ्गः शीतशब्दः द्वितीया विभक्तिः एकवचनं। निवारयितुम् अव्ययः। तरुतलम् अकारान्तः नपुंसकलिङ्ग तरुतलशब्दः द्वितीया विभक्तिः एकवचनम्। अवातरन् अवपूर्वक त्रिप्लवनसन्तरणयोः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। सहसा अव्ययः एव अव्ययः। ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। प्लवङ्गमाः अकारान्तः पुल्लिङ्गः प्लवङ्गमशब्दः प्रथमा विभक्तिः बहुवचनं। ते विशेषणं प्लवङ्गमाः विशेष्यः। वह्नेः कणः वह्निकणः ते वह्निकणाः। तरोः तलं तरुतलं तत् तरुतलं। प्लवेन गच्छति इति प्लवङ्गमः ते प्लवङ्गमाः। वे अग्नि की चिंगारियाँ ऐसा मानकर उनके द्वारा ठंड भगाने के लिए वे बंदर अकस्मात ही पेड़ से नीचे उतरे। गुंजाफलानां राशिं कृत्वा फूत्कुर्वन्तः समन्तादतिष्ठंश्च। गुंजाफलानाम् अकारान्तः नपुंसकलिङ्ग गुंजाफलशब्दः षष्ठी विभक्तिः बहुवचनं। राशिम् इकारान्तः पुल्लिङ्गः राशिशब्दः द्वितीया विभक्तिः एकवचनं। कृत्वा अव्ययः। फूत्कुर्वन्तः तकारान्तः पुल्लिङ्गः फूत्कुर्वत् शब्दः प्रथमा विभक्तिः बहुवचनं। समन्तात् अव्ययः। अतिष्ठन् स्थागतिनिवृत्तौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं च अव्ययः। गुंजाफलों के ढेर को बनाकर फूत्कार करते हुए चारों ओर ठहरे। हासास्पदं तत्तेषां चेष्टितं वीक्ष्य नीडस्थः कोऽपि विहगो वदत्। हासास्पदम् अकारान्तः नपुंसकलिङ्ग हासास्पदशब्दः द्वितीया विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनं। चेष्टितम् अकारान्तः नपुंसकलिङ्ग चेष्टितशब्दः द्वितीया विभक्तिः एकवचनं। वीक्ष्य अव्ययः। नीडस्थः अकारान्तः पुल्लिङ्गः नीडस्थशब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। विहगः अकारान्तः पुल्लिङ्गः विहगः शब्दः प्रथमा विभक्तिः एकवचनम्। अवदत् वद व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। हासास्पदं तत् विशेषणे चेष्टितं विशेष्यः। नीडस्थः विशेषणं। कः विशेषणं। विहगः विशेष्यः। नीडे तिष्ठति इति नीडस्थः। विहाय सा गच्छति इति विहगः। हास्यास्पद उनके उस चेष्टा को देखकर घोंसले में स्थित कोई पक्षी बोला। भो भो मूर्खतमाः एव सर्वे यूयम्। भो अव्ययः। मूर्खतमाः अकारान्तः पुल्लिङ्गः मूर्खतमशब्दः प्रथमा विभक्तिः बहुवचनम्। एव अव्ययः। सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। तुम सब मूर्ख ही हैं।
न ते वह्निकणाः किन्तु तत्सर्वाणि गुञ्जाफलानि। न अव्ययः ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, वह्निकणाः अकारान्तः पुल्लिङ्गः वह्निकणशब्दः प्रथमा विभक्तिः बहुवचनं, किन्तु अव्ययः तत्सर्वाणि सर्वनाम नपुंसकलिंग तत्सर्वशब्दः प्रथमा विभक्तिः बहुवचनं, गुञ्जाफलानि अकारान्तः नपुंसकलिंग गुञ्जाफलशब्दः प्रथमा विभक्तिः बहुवचनं। वे अग्नि के कण नहीं किंतु वे सब गुंजाफल हैं। न तैः शीतरक्षा भविष्यति युष्माकमिति। न अव्ययः तैः सर्वनाम पुल्लिंग सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं, शीतरक्षा आकारान्तः स्त्रीलिंगः शीतरक्षा शब्दः प्रथमा विभक्तिः एकवचनं, भविष्यति भूसत्तायां धातुः लृट् लकार प्रथमपुरुषः एकवचनं, युष्माकं सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः बहुवचनम् इति अव्ययः। उनसे तुम्हारी शीत रक्षा नहीं होगी। ततः स कपिवरो पृच्छत्। ततः अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, कपिवरः अकारान्तः पुल्लिङ्गः कपिवर शब्दः प्रथमा विभक्तिः एकवचनम्, अपृच्छत् पृच्छन् जीप्सायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सः विशेषणं कपिवरः विशेष्यः। उसके बाद वह बंदर पूछा, कथम रे ज्ञातं त्वयैतद्। कथम अव्ययः, रे अव्ययः, ज्ञातं अकारान्तः नपुंसकलिंग ज्ञात शब्दः प्रथमा विभक्तिः एकवचनं, त्वया सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः एकवचनं, एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। तेरे द्वारा यह कैसे जाना गया। सः खगः स्वस्थानात् साटोपं प्रत्यभाषत। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, खगः अकारान्तः पुल्लिंगः खग शब्दः प्रथमा विभक्तिः एकवचनं, स्वस्थानात् अकारान्तः नपुंसकलिंग स्वस्थान शब्दः पंचमी विभक्तिः एकवचनं, साटोपम् अव्ययः प्रत्यभाषत प्रतिपूर्वक भाषाव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सः विशेषणं खगः विशेष्यः। वह पक्षी अपने स्थान से अट्टहासपूर्वक बोला, युष्माकं हस्तपादं वर्तते। युष्माकं सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः बहुवचनं, हस्तपादम् अकारान्तः नपुंसकलिंग हस्तपाद शब्दः प्रथमा विभक्तिः एकवचनं, वर्तते वृत्तिवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं, हस्तौ च पादौ च हस्तपादम्। तुम्हारे हाथ पैर हैं, तथापि न कुत्रापि रचितं गृहं युष्माभिः। तथा अव्ययः अपि अव्ययः, न अव्ययः कुत्र अव्ययः अपि अव्ययः, रचितम् अकारान्तः नपुंसकलिंग रचित शब्दः प्रथमा विभक्तिः एकवचनं, गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः प्रथमा विभक्तिः एकवचनं, युष्माभिः सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः बहुवचनं, रचितं विशेषणं गृहं विशेष्यः। फिर भी तुम्हारे द्वारा कहीं भी घर नहीं बनाया गया। अहम तो हस्तहीनः सुखं वसामि स्वनिलये। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं, तु अव्ययः हस्तहीनः अकारान्तः पुल्लिङ्गः हस्तहीन शब्दः प्रथमा विभक्तिः एकवचनं, सुखम् अकारान्तः नपुंसकलिंग सुख शब्दः द्वितीया विभक्तिः एकवचनं, वसामि वसनिवासे धातुः लट् लकार प्रथम उत्तमपुरुषः एकवचनं, स्वनिलये अकारान्तः पुल्लिङ्गः स्वनिलय शब्दः अकारान्तः नपुंसकलिंग स्वनिलय शब्दः सप्तमी विभक्तिः एकवचनं, हस्तेन हीनः हस्तहीनः स्वस्य निलयं स्वनिलयं तस्मिन् स्वनिलये। मैं तो हाथों से रहित होता हुआ भी अपने घर में सुखपूर्वक रहता हूँ। तस्मात् कथयामि गुहा वा गिरिकन्दनं वा सेव्यतामिति। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं, कथयामि कथ वाक्यप्रबन्धे धातुः लट् लकार उत्तमपुरुषः एकवचनं, गुहा आकारान्तः स्त्रीलिंगः गुहा शब्दः प्रथमा विभक्तिः एकवचनं, वा अव्ययः गिरिकन्दरम् अकारान्तः नपुंसकलिंग गिरिकन्दर शब्दः प्रथमा विभक्तिः एकवचनं, वा अव्ययः सेव्यतां शेवरी सेवने धातुः लोट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। उसीलिए कहता हूँ गुहा या कंदरा सेवन किया जाना चाहिए। ततस्ते वानराः स क्रोधमवदन्।
ततः अव्ययः ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं वानराः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः बहुवचनं सक्रोधम् अव्ययः अवदन् वदव्यक्तायां वाचे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं ते विशेषणं वानराः विशेष्यः। उसके बाद वे बंदर क्रोध से बोले, कथम रे वक्रवचनेन अस्मान् उपहससि। कथम अव्ययः रे अव्ययः वक्रवचनेन अकारान्तः नपुंसकलिङ्ग वक्रवचन शब्दः तृतीया विभक्तिः एकवचनम् अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनम् उपहससि उपपूर्वक हसे हसने धातुः लट् लकार मध्यमपुरुषः एकवचनम्। कैसे हमें टेढ़े वचन से उपहास कर रहा है। किम तवानेन व्यापारेण इति किम अव्ययः तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनम् अनेन सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं व्यापारेण अकारान्तः पुल्लिङ्गः व्यापार शब्दः तृतीया विभक्तिः एकवचनम् इति अव्ययः अनेन विशेषणं व्यापारेण विशेष्यः। तेरे इस कृत्य से क्या भूयोपि स पक्षी ताननादृत्य पुनः पुनः आह भूयः अव्ययः अपि अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं पक्षी नकारान्तः पुल्लिङ्गः पक्षिन् शब्दः प्रथमा विभक्तिः एकवचनं तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम् अनादृत्य अव्ययः पुनः अव्ययः आह ब्रूहि व्यक्तायां वाचे धातुः लट् लकार प्रथमपुरुषः एकवचनं सह विशेषणं पक्षी विशेष्यः। फिर भी वह पक्षी उनका अनादर करते हुए फिर बोलता है। किम वृथा क्लेशेन किम अव्ययः वृथा अव्ययः क्लेशेन अकारान्तः पुल्लिङ्गः क्लेश शब्दः तृतीया विभक्तिः एकवचनं। वृथा क्लेश से क्या गम्यतां देशान्तरं विरच्यतां वा गृहमिति गम्यतां गमलरि गतौ धातुः लोट् लकार प्रथमपुरुषः एकवचनं देशान्तरम् अकारान्तः नपुंसकलिङ्ग देशान्तर शब्दः प्रथमा विभक्तिः एकवचनं विरच्यतां विपूर्वक रच प्रत्ययत्ने धातुः लोट् लकार प्रथमपुरुषः एकवचनं वा अव्ययः गृहम् अकारान्तः नपुंसकलिङ्ग गृह शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। देशांतर को जाया जाना चाहिए या घर बनाया जाना चाहिए। तेन भृशं कुपितास्ते कपयो ब्रुवन् तेन सर्वनाम नपुंसकलिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं भृशम् अव्ययः कुपिताः अकारान्तः पुल्लिङ्गः कुपित शब्दः प्रथमा विभक्तिः एकवचनं ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं कपयः इकारान्तः पुल्लिङ्गः कपि शब्दः प्रथमा विभक्तिः बहुवचनम् अब्रुवन् ब्रूहि व्यक्तायां वाचे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं ते विशेषणं कपयः विशेष्यः। उससे बहुत क्रोधित वे बंदर बोले, शिष्टाचारं किंचित उपदिशामो अधुना त्वामिति। शिष्टाचारम् अकारान्तः पुल्लिङ्गः शिष्टाचार शब्दः द्वितीया विभक्तिः एकवचनं किंचित अव्ययः उपदिशामः उपपूर्वक दिशा अतिसर्जने धातुः लट् लकार उत्तमपुरुषः एकवचनम् अधुना अव्ययः त्वां सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनम्। अब तुम्हें कुछ शिष्टाचार का उपदेश देते हैं। इत्युक्त्वा चीत्कृत्य तैः प्लवंगमैः नाशितं तस्य विहगस्य निलयं कुलं च इति अव्ययः उक्त्वा अव्ययः चीत्कृत्य अव्ययः तैः सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः बहुवचनं प्लवंगमैः अकारान्तः पुल्लिङ्गः प्लवंगम शब्दः तृतीया विभक्तिः बहुवचनं नाशितम् अकारान्तः नपुंसकलिङ्ग नाशित शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं विहगस्य अकारान्तः पुल्लिङ्गः विहग शब्दः षष्ठी विभक्तिः एकवचनं निलयम् अकारान्तः नपुंसकलिङ्ग निलय शब्दः प्रथमा विभक्तिः एकवचनं कुलम् अकारान्तः नपुंसकलिङ्ग कुल शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। तैः विशेषणं प्लवंगमैः विशेष्यः नाशितं विशेषणं निलयं कुलं विशेष्यौ तस्य विशेषणं विहगस्य विशेष्यः।
ऐसा कहकर उन बंदरों के द्वारा चीत्कार करके उस पक्षी का घर और कुल नष्ट किया गया। अन्यान्यपि बहूनि नीडानि तत्रासन्। अन्यानि सर्वनाम नपुंसकलिंग, अन्यत् शब्दः प्रथमा विभक्तिः बहुवचनम्, अपि अव्ययः बहूनि उकारान्तः नपुंसकलिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं। नीडानि अकारान्तः नपुंसकलिंग नीड शब्दः प्रथमा विभक्तिः बहुवचनं। तत्र अव्ययः आसन् असभुवि धातुः लङ् लकार प्रथमपुरुषः बहुवचनम्। अन्यानि बहूनि विशेषणे, नीडानि विशेष्यः। और भी बहुत सारे घोंसले वहाँ थे। उत्सादितानि तान्यपि तैः। उत्सादितानि अकारान्तः नपुंसकलिंग उत्सादित शब्दः प्रथमा विभक्तिः बहुवचनं। तानि सर्वनाम नपुंसकलिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनम्। अपि अव्ययः तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनम्। उनके द्वारा वे भी नष्ट किए गए। उपदेशो हि मूर्खाणां प्रकोपाय न शान्तये, पयः पानं भुजंगानां केवलं विषवर्धनम्। उपदेशः अकारान्तः पुल्लिंगः उपदेश शब्दः प्रथमा विभक्तिः एकवचनं। हि अव्ययः मूर्खाणाम् अकारान्तः पुल्लिंगः मूर्ख शब्दः षष्ठी विभक्तिः बहुवचनं। प्रकोपाय अकारान्तः पुल्लिंगः प्रकोप शब्दः चतुर्थी विभक्तिः एकवचनं। न अव्ययः शान्तये इकारान्तः स्त्रीलिंगः शान्ति शब्दः चतुर्थी विभक्तिः एकवचनं। पयः पानम् अकारान्तः नपुंसकलिंग पयः पान शब्दः प्रथमा विभक्तिः एकवचनं। भुजंगानाम् अकारान्तः पुल्लिंगः भुजंग शब्दः षष्ठी विभक्तिः बहुवचनं। केवलम् अव्ययः विषवर्धनम् अकारान्तः नपुंसकलिंग विषवर्धन शब्दः प्रथमा विभक्तिः एकवचनं। पयसः पानं पयः पानं विषस्य वर्धनं विषवर्धनम्। मूर्खों को उपदेश देना उनके क्रोध को बढ़ाने के लिए ही, न कि शांति के लिए। सांपों को दूध पिलाना केवल उनके विष को ही बढ़ाता है। इति 12 पाठः।